सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा। ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। सुप्रभातम्। अस्तु। लकार अभ्यासः कुर्मः इदानीं। लट् लकारः। उषा भगिनी वदतु। उषा भगिनी अस्ति वा? लट् लकारः आं पठति लट्। पठति पठतः पठन्ति पठसि पठतः पठथ पठा पठामि पठावः पठाम। सम्यक्। लङ् लकारः अपि वदतु। लङ् लकारः अपठत् अपठताम् अपठन् अपठः अपठथम् अपठथ अपठम् अपठाव अपठाम। सम्यक्। दीप्ति भगिनी लृट् लकार लोट् लकार वदतु। लुट् लकार परस्मैपदी पठिष्यति पठिष्यतः पठिष्यन्ति पठिष्यसि पठिष्यथः पठिष्यथ पठिष्यामि पठिष्यावः पठिष्यामः देन् इट् कम्स् लोट् लकार पठतु पठतां पठन्तु पठ पठतं पठत पठानि पठाव पठाम। सम्यक्। लट् लकार आत्मनेपदी धातु। विजया भगिनी वदतु। लट् एण्ड् लङ्। नमस्ते भगिनि। नमस्ते। लट् लकारः आत्मनेपदी धातु वन्द् धातु वन्दते वन्देते वन्दन्ति वन्दसे वन्देथे वन्दद्वे वन्दे वन्दावहे वन्दामहे। लङ् लकारः आत्मनेपदी वन्द् धातु अवन्दत अवन्देताम् अवन्दन्त अवन्दताः अवन्देथाम् अवन्दध्वम् अवन्दे अवन्दावहि अवन्दामहि। अस्तु सम्यक्। उषा भगिनी लृट् लकार लोट् लकार वन्द् धातु वदतु। वन्द् धातु लिट्स् अण्ड् लोट्स् वन्दिष्यते लिट् लकारः सम्यक् एव वदतु। वन्दिष्यते वन्दिष्येते वन्दिष्यन्ते वन्दिष्यसे वन्दिष्येते वन्दिष्यद्वे वन्दिष्ये वन्दिष्यावगे वन्दिष्यामगे। बहु सम्यक्। लोट् लोट् वन्दतां वन्देतां वन्दन्तां वन्दस्व वन्देतां वन्दत्वं वन्दै वन्दावहे वन्दामहे। next we go to this. I hope this is all by heart for you, but still we are just doing the practice every day so that you remember. Okay. दीप्ति भगिनी राम शब्दः वदतु। रामशब्द अकारान्तः पुल्लिङ्गः रामशब्द रामः रामौ रामाः रामं रामौ रामान् रामेण रामाभ्यां रामैः रामाय रामाभ्यां रामेभ्यः रामात् रामाभ्यां रामेभ्यः रामस्य रामयोः रामाणां रामे रामयोः रामेषु हे राम हे रामौ हे रामः। बहु सम्यक्। विजया भगिनी लता शब्दं वदतु। आकारान्तः स्त्रीलिङ्गः लता शब्दः लता लते लताः लता लते लताः लतया लताभ्यां न भगिनी एकनिमिषं द्वितीया विभक्ति वदतु। लतां लते लताः अस्तु। लतया लताभ्यां लताभिः
लतायै लताभ्यां लताभ्यः लतायाः लताभ्यः लतायाः लतयोः लतानां लतायां लतयोः लतासु हेलते हेलते हेलताः बहु सम्यक् नदी शब्दं वदतु उषा भगिनी ईकारान्तः स्त्रीलिङ्गः नदी शब्दः नदी नद्यौ नद्यः नदीं नद्यौ नदीः नद्या नदीभ्यां नदीभ्यः नद्यै नदीभ्यां नदीभ्यः नद्याः नदीभ्यां नदीभ्यः नद्याः नद्यो नदिना नद्याः नद्योः नदीना ओके नद्याः नद्योः नदीनां नद्यां नद्योः नदीषु हे नदी हे नद्यौ हे नद्यः सम्यक् फलशब्दः दीप्ति भगिनी अकारान्तः नपुंसकलिङ्गः फलशब्दः फलं फले फलानि फलं फले फलानि फलेन फलाभ्यां फलैः फलाय फलाभ्यां फलेभ्यः फलात् फलेभ्यां फलात् फलाभ्यां फलेभ्यः फलस्य फलयोः फलानां फले फलयोः फलेषु हे फल हे फले हे फलानि बहु सम्यक् अस्तु सो विशेषविशेषणमेव विल् कण्टिन्यू सो का वक्तुं शक्यते विशेषविशेषणम् इति का इति विशेषविशेषणं कैन यू डिफाइन जि यस्य पदस्य वैशिष्ट्यं भवति नामपदं विशेष्यं कथ्यते कथ्यते विशेषं नाम इति कथ्यते विशेषणं किम् न श्रूयते यत् पदं विशेष्ट्यं नामपदस्य वैशिष्ट्यं वदति वैशिष्ट्यं वदति यस् विशेषणं भवति नामपदस्य विशेषणं तत् सम्यक् विशेषणं बहु सम्यक् So, यस्य पदस्य वैशिष्ट्यं भवति यस्य नामपदं भवति तद् भवति विशेष्यम् इति विशेषणं किं भवति विशेष्यस्य वैशिष्ट्यं यत् शब्दं वदति तत् विशेषणम् इति विशेषणम् इति भवति यथा उन्नतः बालकः पठति अत्र बालकः इति पदं विशेष्यम् उन्नतः इति पदं विशेषणं नीलः मेघः चलति अत्र मेघः इति पदं विशेष्यं नीलः इति पदं विशेषणम् अनन्तरं यल्लिङ्गं यद्वचनं या च विभक्ति विशेषस्य तल्लिङ्गं तद्वचनं सा च विभक्ति विशेषणस्य इत्युक्ते विशेषस्य लिङ्गं वचनं विभक्ति यथा भवति तथैव भवति विशेषणस्य अपि इति वयं दृष्टवन्तः किल लिङ्गम् उत्तमबालकः उत्तमः बालकः उत्तमा बालिका इति स्त्रीलिङ्गे उत्तमं फलम् इति नपुंसकलिङ्गे वचनमपि उत्तमः बालकः एकवचने उत्तमौ बालकौ द्विवचने उत्तमाः बालकाः बहुवचने विभक्तिस्वरूपम् उत्तमं बालकं प्रथमा विभक्ति उत्तमौ बालकौ किं भवति उत्तमौ बालकौ द्वितीया विभक्ति प्रथमा उत्तमं बालकं द्वितीया विभक्ति उत्तमौ बालकौ अपि द्विवचनं द्वितीया विभक्ति उत्तमान् बालकान् बहुवचनं द्वितीया विभक्ति मध्ये भवति
एतावता वयं दृष्टवन्तः किल सो अत्र पश्यतु केचन वाक्यानि अहं अत्र लिखितम् अस्ति उत्तमः बालकः मार्गे चलति उत्तमः बालकः अत्र विभक्ति किं भवति अत्र प्रथमा विभक्ति अध्यापकः उत्तमं बालकं पश्यति उत्तमं बालकम् इति किं विभक्ति मध्ये द्वितीया विभक्ति एतादृशम् अहं सप्तविभक्ति मध्ये अहं वाक्यानि लिखितानि अस्ति अत्र पश्यतु रामः उत्तमेन बालकेन सह क्रीडति उत्तमेन बालकेन इति तृतीया विभक्ति मध्ये भवति उत्तमाय बालकाय पुस्तकं ददातु उत्तमात् बालकात् स्यूतं स्वीकरोतु उत्तमात् बालकात् पञ्चमी विभक्ति उत्तमस्य रामस्य अनुजः लक्ष्मणः इति षष्ठी विभक्ति उत्तमे रामे जनाः स्निह्यन्ति इति सप्तमी विभक्ति मध्ये भवति now what I want you to do is ekah you can take one of the visheshana words it can be sundarah chaturah unnatah anything you take one of it swikarotu etadrisham sapta vibhakti मध्ये वाक्यं रचयतु इदानीं नौ सम्प्रति करोतु take your notebooks I want each one of you to do this did you understand Yes, we understand. आम् So we have to take each one anyone. Anyone you take, say for example, you can take Chaturah, you can take Sundarah, you can take Unnatah, take anyone, okay? And form sentences in all the 7 vibhaktis now, and you have to tell me. Okay? I will give you a few minutes, finish it off and let me know. Ma'am, one example you tell, ma'am. I have given example, no? Uttamah balakah marge chalati, adhyapakah uttamam balakam pashyati, dvitiya vibhakti. I have given, no? No, here. Can you see the screen? Oh, yeah, ma'am, yeah. Same type you have to make, that's it. With all the 7 vibhaktis you make.
Can I say Bhagini? वदतु भगिनि। Okay. सुन्दरः बालकः मार्गे चलति। हम्म, अहं सुन्दरं बालकं पश्यामि। बहु सम्यक्। सः सुन्दरेण बालकेन सह क्रीडति। अस्तु। सुन्दराय बालकाय इदं पुस्तकं ददातु। हम्म, सुन्दरात् बालकात् स्यूतं स्वीकरोतु। हम्म, सुन्दरस्य बालकस्य अनुजः लक्ष्मणः। हम्म, सुन्दरे बालके जनाः स्निह्यन्ति। अस्तु सम्यक्। अन्य जी आं विजय। उन्नतः वृक्षः मार्गे अस्ति जनकः उन्नतं वृक्षं पश्यति तृतीया विभक्ति अन्ते में जनकः उन्नताय वृक्षाय जलं ददाति जनकः उन्नतात् वृक्षात् फलं स्वीकरोति उन्नतस्य वृक्षस्य नाम आम्रः उन्नते वृक्षे जनाः स्निह्यन्ति तृतीया विभक्ति जनकः उन्नतेन वृक्षेण என்ன பண்ணலான்னு जलं ददति जलं ददाति வந்து चतुर्थी ओहो उन्नतेन वृक्षेण सह जनकः उन्नते no idea Make something maybe क्रीडन्ति like swing make something else otherwise. जनकः उन्नतेन बालकेन सह क्रीडति सम्यक्। उषा भगिनी பகினி இன்னும் நான் மேக் பண்ணல பகினி, எனக்கு கொஞ்சம் டைம் தேவைப்படுது பகினி. எவ்வளவு தூரம் பண்ணிருக்கீங்க பகினி? நான் இந்த சவனம் இப்பதான் காப்பி பண்ணி எழுதியிருக்கேன், இனிமேல் தான் பகினி நான் மேக் பண்ணணும். சரி, just tell the words. उत्तमः बालकः मार्गे चलति, अध्यापकः उत्तमं बालकं पश्यति, रामः उत्तमेन बालकेन सह क्रीडति, उत्तमाय बालकाय पुस्तकं ददातु, उत्तमात् बालकात् स्यूतं स्वीकरोतु, उत्तमस्य रामस्य अनुजः लक्ष्मणः, उत्तमे रामे जनाः स्निह्यन्ति स्निह्यन्ति ஸ்னிஹ்யந்தி. இப்பதான் பகினி எனக்கு புடிபட்டிருக்கு. சரி, ஓகே, ஒன்றும் பிரச்சனை இல்லை. நான் மேக் பண்ணிட்டு உங்களுக்கு அனுப்பி விடுறேன் பகினி. ஓகே ஓகே, நோ ப்ராப்ளம். ஓகே. These are little extras, okay, not exactly which is there in the book, a little bit extra for your knowledge. So Vishesha Visheshana Bhavaha, there are three types of Visheshana: Gunavachaka, Sankhya-vachaka, Sarvanama Visheshana. So here Gunavachaka means that which tells a Gunam, characteristics, a character, okay, that is called as the Gunavachaka. So you have a Guna in one of the Shabdas, so that Guna you are bringing it out, okay. So like Guna Doshaha iti. So what are the various gunas that you can find in Gunavachaka Visheshanam? Guna Doshaha, Dayaluhu, Kruraha, Dushtaha, Saralaha ityadi. So all these are the gunas of a person or something, okay. So here I have given an example for this: Kruraha Simhaha, Dushtaha Balakaha iti. So you can have these, no, Kruraha Simhaha Vane Brahmati, something, okay, whatever. Kriya Padams I am not writing, I am just writing how you can use it. Kruraha Simhaha, Dushtaha Balakaha iti. The Varnaha, Varnaha ityukte color.
वर्णः श्वेतः कृष्णः रक्तः पीतः हरितः नीलः all the colors, that is varnah. So पीतं वस्त्रं हरितः पर्णः एतादृशं वयम् उपयोगं कर्तुं शक्नुमः. आकारः आकारः इत्युक्ते how does he look, no? Some person looks tall, short, all these things we tell, no? That आकारः. उन्नतः विशालः ज्येष्ठः कनिष्ठः ज्येष्ठः elder कनिष्ठः small ज्येष्ठः also for older we use ज्येष्ठः कनिष्ठः दीर्घः लघुः स्थूलः all these things are विशेषणपदम्. For that example दीर्घालता उन्नतः वृक्षः इति. रुचिः स्वादः your taste, no? The different types of taste also comes under the विशेषणपदम्. मधुरः आम्लः कटुः तिक्तः लवणः कषायः एतादृशं. मधुरं फलं फलम् इति नपुंसकलिङ्गम् अतः मधुरं all those things you have to take care. So what is the vibhakti, what is the lingam, what is the vachanam, you have to take care and then you have to do. So madhuram phalam amlah amrah iti. Then kalabodhakah ityukse kalam, time, it tells you the time. prachinah naveenah puratanah नूतनः इति. नूतना शाटिका न्यू सारी नूतना शाटिका. प्राचीनं भवनम् ओल्ड भवनम्. So all these things. स्पर्शबोधकः स्पर्श इत्युक्ते when you touch how is the feeling. कठोरः it is hard कठोर. कोमल. So all these things will come under the स्पर्शबोधकः. कठोरः शिलाखण्डः कोमलं पुष्पम् इत्यादि. So all these things come under the गुणवाचक विशेषणम्. Okay, this is I'm giving you all these things so you have a good understanding. Then you have the सर्वनाम विशेषणम्. सर्वनाम शब्दाः वयं जानीमः किल. सः all those shabda saha sa sarva yam idam all these things are sarvanama shabdah. So that also can be used as the visheshana padam. Saha balakah gacchati. Balakah iti visheshyamatra saha iti visheshana padam. Kintu saha sarvanama padam api asti. So saha balakah gacchati. सर्वे बालकाः अत्र आगच्छन्तु. सर्वे बालकाः इति विशेष्यपदं. सर्वे इति बालकाः बहुवचनं समानं सर्वे अपि. सर्वे सर्वनामपदं भवति. सर्वे बालकाः अत्र आगच्छन्तु. इयं बालिका सम्यक् नृत्यति. बालिका इति पदं विशेष्यं स्त्रीलिङ्गपदं भवति अतः इयम् इति अस्ति अत्र. इयं सर्वनामपदम्. इयं बालिका सम्यक् नृत्यति. इदं काव्यं कालिदासेन रचितं. काव्यम् इति पदं नपुंसकलिङ्गपदम्. इदम् इति नपुंसकलिङ्गसर्वनामपदम् अस्ति अतः इदं काव्यं कालिदासेन विरचितम्. For pullinga सः बालकः अस्ति किल. सर्वे बालकाः अपि पुल्लिङ्गपदमेव. अस्तु वा. संख्यावाचकविशेषणं. संख्या इत्युक्ते नम्बर्स् न्यूमरल्स् इति अस्ति किल. संख्यावाचकशब्दाः विशेषणाः भवन्ति. संख्या शब्दं यत् अस्ति एकं द्वे त्रीणि चत्वारि तदपि किं भवति विशेषणपदम् अपि भवति. विशेषस्य यथा लिङ्गं वचनं विशेषणं भवति अतः किं भवति अत्र लिङ्गं वचनं विभक्ति विशेषस्य यथा भवति तथैव स्वीकरोति. अस्तु वा. अतः विशेषस्य यथा लिङ्गं वचनं विभक्तिः तथैव स्वीकुर्वन्ति.
संख्यावाचकविशेषणमपि। एक द्वि त्रि चतुर्शब्दाः त्रिषु लिङ्गेषु भिन्नरूपं स्वीकुर्वन्ति। अत्र दिस् इस् द मेन् थिङ्ग्। एक द्वि त्रि चतुर् 1 2 3 4 these shabdaः त्रिषु लिङ्गेषु in all the three lingas, pullingam, strilingam, napunsakalingam, it has the various different forms. Bhinna roopam svikurvanti. It takes different forms. Okay, ekah, eka, ekam iti bhavati atra. Panchatah trishu lingeshu samana roopam bhavati. So from 5 there is no change with regard to the lingam. Ekavachanam va, sorry, pullingam va, strilingam va, napunsakalingam va, kimapi lingam bhavatu, किन्तु रूपं समानमेव भवति. तत्र there is no difference in that. Okay, अत्र पश्यतु विशेष विशेषण भाव एक. See eka, how it is coming in pullingam, it comes as ekah. In strilingam eka, napunsakalingam ekam. Similarly द्वि शब्दः द्वौ इति पुल्लिंगे भवति, द्वे इति स्त्रीलिंगे भवति, नपुंसकलिंगे द्वे. Similarly you see for three शब्दः त्रयः इति पुल्लिंगे, तिस्रः स्त्रीलिंगे, त्रीणि इति नपुंसकलिंगे भवति. Then चतुर्शब्दः पुल्लिंगे चत्वारः इति भवति, स्त्रीलिंगे चतस्रः इति भवति, नपुंसकलिंगे चत्वारि. पञ्चतः पश्यतु समानमेव. पञ्च पुल्लिंगे अपि पञ्च, स्त्रीलिंगे पञ्च, नपुंसकलिंगे अपि पञ्च. समानं. दश दश दश. पुल्लिंगे स्त्रीलिंगे नपुंसकलिंगे दश इति एव रूपं भवति. Okay, so the change is, it is different. The change in different forms are there only for 1 2 3 and 4. This you should remember. From 5 onwards there is no change with respect to the lingam. This you have to keep in mind. Okay, so like for example we have ekah balakah shlokam pathati. एका बालिका, बालकः पुल्लिंग भवति अतः एकः. एका बालिका श्लोकं पठति, बालिका इति स्त्रीलिंगे भवति अतः एका. एकं पुस्तकं, पुस्तकं नपुंसकलिंगम् अतः एकम्. एकं पुस्तकम् अत्र अस्ति. द्वे बालिके मार्गे गच्छतः, बालिके इति पदं द्विवचनं स्त्रीलिंगपदं भवति अतः द्वे. द्वे बालिके मार्गे गच्छतः. पञ्च पाण्डवाः सन्ति, पाण्डवाः इति बहुवचने भवति, पञ्च इति पदं पञ्च अपि. किमपि भेदः नास्ति अत्र, लिङ्गं वा वचनं वा तत्र भेदः नास्ति. पञ्च इति पदं सर्वदा बहुवचने एव आगच्छति अतः पञ्च पञ्च इति भवति. अस्तु, अत्र पश्यतु अकारान्तः नित्यम् एकवचनान्तः एकशब्दः. एकशब्दः सर्वदा कथं भवति, एकवचने एव भवति किल, सर्वदा एकवचने एव भवति. अतः पुल्लिंगे कथं भवति, स्त्रीलिंगे कथं भवति, नपुंसकलिंगे कथं भवति इति अत्र पश्यामः. पुल्लिंगं कथं भवति, प्रथमा मध्ये एकः, द्वितीया एकम्, एकेन, एकस्मै, एकस्मात्, एकस्य, एकस्मिन्. कः किं शब्दं जानन्ति किल, सर्वनामपदं किं शब्दं जानन्ति किल, तत्र कः कदा भवति, सारी कथं भवति, कः, कं, केन, कस्मै, कस्मात्, कस्य, कस्मिन्. So you just have to add an a.
So it becomes ekah, ekam, ekena, ekasmai, ekasmat, ekasya, ekasmin iti. स्त्रीलिंगे समानं का किं शब्दस्य स्त्रीलिंगपदं कथं भवति का कां कया कस्यै कस्याः कस्याः कस्यां समानमेव अत्र अपि एका एकाम् एकया एकस्यै एकस्याः एकस्याः एकस्याम् इति नपुंसकलिंगे एकम् एकम् अन्य सर्वं पुल्लिङ्गवत् एव भवति एकम् एकम् एकेन एकस्मै एकस्मात् एकस्य एकस्मिन् इति this is understood, this much is clear. अस्तु अत्र द्विवचनान्तः सो द्वि इति शब्दः नित्यं कथं भवति द्विवचनान्तः एव भवति so obviously two will always come in the dvivachanam only, isn't it? It cannot be one, it cannot be many, it has to be always has to be dvi, that is dve only, that is two only, isn't it? So dvivachana madhye eva bhavati atra nityam dvivachanantam. So this is very easy, you see, in pullingam dvau, then tritiya chaturthi panchami dvabhyam, so dvabhyam, shashti saptami द्वयोः, so both द्वयोः so द्वौ द्वाभ्यां द्वयोः इति स्त्रीलिंगे कथं भवति द्वे द्वाभ्यां द्वयोः. So if you see from this table, that is why I drew this table, when you see this it is very clear from tritiya to saptami. If you see pullingam, strilingam, napunsakalingam, everything is same, isn't it? So we need not get confused. So where is the change coming? Change is coming only in prathama and dvitiya, isn't it? That is, prathama dvitiya both are same, but that is where the change is there. So in prathama and dvitiya, when it is pullingam it is dvau, when it is strilingam it is dve, when it is napunsakalingam it is dve. Okay, so this is very simple, but you have to remember this without getting confused. Next we have the three shabda. So obviously we know ekavachanam, dvivachanam, bahuvachanam. So anything which is more than two is always what? Bahuvachanam. So obviously from three everything is bahuvachanam, correct? So that is why they are telling here ikarantaha nityam bahuvachanantaha tri shabdaha iti. So nityam bahuvachanantaha tri shabdaha. So how does it take the form? In pullingam it takes trayaha, dvitiya treen, tribhihi, tribhyaha, trayanam, trishu. In strilinge tisraha, tisrubhihi, tisrubhyaha, tisrinam, tisrishu. In napunsakalingam त्रीणि, त्रिभिः, त्रिभ्यः, trayanam, trishu. So this is how it is. Okay. Now ikaranta nitya bahuvachanam tri shabdah deepti bhagini pathatu. पुल्लिंगम स्त्रीलिंगम नपुंसकलिंगम एकवारं पठतु. अस्तु भगिनि. ईकारान्त नित्य बहुवचनान्त त्रि शब्दः. पुल्लिंगम त्रयः त्रीन् त्रिभिः त्रिभ्यः त्रयाणां त्रिषु. सम्यक्. स्त्रीलिंगम तिस्रः तिस्रुभिः तिस्रुभ्यः तिसृणां तिसृषु. नपुंसकलिंग त्रीणि त्रिभिः त्रिभ्यः त्रयाणां त्रिषु. बहु सम्यक्. Okay, so this forms you have to remember. So when it is a strilinga padam, don't write trayaha or trini. So if there are shatika, three shatikas are there, then how will you say? You have to think of the vibhakti first. So
विभक्ति से प्रथमा विभक्ति. How will you say? त्रिस्रः शाटिकाः तिस्रः शाटिकाः. अस्ति तिस्रः सन्ति शाटिकाः. सन्ति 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 तिस्रः शाटिकाः सन्ति. अस्तु. सन्ति. If it is पुस्तकं, त्रीणि पुस्तकानि सन्ति. सम्यक्. त्रीणि पुस्तकानि सन्ति. Okay. So remember that it will always come in bahuvachanam. So when it is bahuvachanam, you should always use the kriya padam also. You should be taking care. Okay. So okay. Next, रेफान्तः नित्य बहुवचनान्तः चतुर्शब्दः. What is this रेफान्तः? र इति पदम् अस्ति किल, चतुर् इति रकारे र is there in the end, you see र is there, so it says रेफान्तः नित्यं बहुवचनान्तः शब्दः. So पुल्लिङ्गं कथं भवति अत्र? चत्वारः. द्वितीया विभक्ति मध्ये you see चतुरः. So here we have to be careful. Chaturaha, when they say, immediately what we start thinking? Clever. Okay, but you should think what is the context in that sentence, whether they are talking about something about the clever boy or something, or are they talking about four. Okay, this place you should not get confused. Dvitiya vibhakti madhye chaturaha iti bhavati. This we should keep in mind. I am saying all this because I have experienced my confusion. That is why. Next, tritiya chaturbhihi. Chaturbhihi. चतुर्थी चतुर्भ्यः. पंचमी चतुर्भ्यः. षष्ठी चतुर्णाम. सप्तमी चतुर्षु. In Strilingam, see, it becomes chatasraha. It becomes chatasraha. So Dvitiya also chatasraha. So Strilinge Prathama and Dvitiya both are chatasraha. Tritiya chatasribhihi. Chatasribhihi. Then Chaturthi chatasrubhyah. Panchami chatasrubhyah. Shashti chatasrunam. Saptami chatasrishu. In Napunsakalinge chatvari. So again chatvari, chatvari, chaturbhihi, chaturbhyah, chaturbhyah, chaturnam, chaturshu. So pullinge chatvaraha, चतुरः चतुर्भिः चतुर्भ्यः चतुर्भ्यः चतुर्णाम चतुर्षु. स्त्रीलिंगे चतस्रः चतस्रः चतस्रुभिः चतस्रुभ्यः चतस्रुभ्यः चतस्रुणाम चतस्रुषु. नपुंसकलिंगे चत्वारि चत्वारि चतुर्भिः चतुर्भ्यः चतुर्भ्यः चतुर्णाम चतुर्षु. अस्तु. उषा भगिनी एकवारं पठतु. रेफानन्तः नित्यं बहुवचनान्तः चतुरः सप्तः. चतुर्शब्दः. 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 पुल्लिङ्गं चत्वारः चतुरः चतुर्भ्यः चतुर्भिः चतुर्भ्यः चतुर्भ्यः चतुर्णाम चतुर्षु. वेरी गुड. स्त्रीलिंगं चतस्रः चतस्रः चतस्रुभिः चतस्रुभ्यः चतस्रुभ्यः चतस्रुणाम चतस्रुषु. नपुंसकलिंगं चत्वारि चत्वारि चतुर्भिः चतुर्भ्यः
चतुर्भ्यः चतुर्भ्यः चतुर्णां चतुर्षु सम्यक्. Okay. So this one you see pancha, shash and dashan. These are all these after 4. From 5 onwards all the rupams will be same for all the lingas. Okay. Panchatah trishu lingeshu samana rupamevi bhavati. So you can say pancha shatikaha, pancha pustakani, pancha balakaha. Okay, for whether it is balakaha or pustakani or shatika, the form does not change at all. Okay, here I have given 3. Panchan iti shabdah bhavati. Atha pancha pancha panchabhihi panchabhyah panchabhyah panchanam panchasu. Okay, all these are like the Rama Shabda only. So when it comes to this, sorry, not Rama Shabda. No, I will not confuse you. Okay, pancha pancha panchabhihi panchabhyah panchabhyah panchanam panchasu. Shash shat shat shatbhihi shatbhyah shatbhyah shannam shatsu. Here I have given this because there is this a little different word shannam iti bhavati kila. That one you should remember. Shannam and shatsu. All the other places you see shad becomes shad, but in again saptami when it comes it becomes shatsu. So these forms you have to remember a little bit. Don't make a mistake. Dashan dasha sabdah dasha dasha dashabhihi dashabhyah dashabhyah dashanam dashasu. Okay, so I think this much should be clear. So these are the examples which are given in the book. So we will do these now. Okay, so we'll start from Deepti Bhagini. Trayanam vadatu. Only to read, okay. Tatra ekah balakah क्रीडति. एका बालिका विद्यालयं गच्छति. एकः बालकः क्रीडति. विशेष्यं किं विशेषणं किं पुल्लिङ्गं वा लिङ्गं किं तदेव. ओके, नंबर 1. तत्र एकः बालकः क्रीडति. विशेष्य बालकः विशेषणम् एकः both are in पुल्लिङ्ग. सम्यक्. एका बालिका विद्यालयं गच्छति. विशेषणं स्त्रीलिङ्ग, बालिका विशेष्य and एका विशेषणम्. एकं फलं नष्टमस्ति नपुंसकलिङ्ग and विशेष्य फलं विशेषणम् एकं. बहु सम्यक्. अनन्तरम् उषा भगिनी. त्रयः चोराः मार्गे धावन्ति. चोराः विशेषणं त्रयः विशेष्यं पुंलिङ्गं पुल्लिङ्ग. then what ma'am? Enough. वचनं किं भवति? वचनं चोराः बहुवचनं. त्रयः is also बहुवचनं ma'am. Sure. त्रयः. This is nitya bahuvachana. This is nitya bahuvachana, right? Nitya bahuvachana. Yes. Don't get confused by the form. When it says trayah, it looks like Ramah, so it should be single. No, don't get confused. Whenever it is 3, it is always bahuvachanam only. Okay. Okay. So trayah choraha bahuvachane asti. Next. Okay. Next one. Yes ji. Trayah choraha finished. Trayah Next महिलाः. त्रयः नास्ति अत्र. तिरत्रः या मैम. तिस्रः महिलाः विपणिं गतवत्यः.
महिलाः विशेषणं तिस्रय महिलाः विशेषणं तिस्रयः विशेषणं विशेषणं तिस्रः विशेषणं महिलाः विशेष्यं लिङ्गं लिङ्गं स्त्रीलिङ्गं स्त्रीलिङ्गं गतवत्यः इति भवति किल वाट् इस् दट् गतवत् ग्रामर् This pratyaya, that is tavatu. तवतु तवतु स्त्रीलिङ्गे तवतु स्त्रीलिङ्ग बहुवचनं सम्यक् बहु सम्यक् नेक्स्ट् वन् उषा भगिनी यादि शभाभवेन सभाभवने शभाभवेन याजि शभाभवने भवने शभाभवने त्रीणि चित्राणि चित्राणि सन्ति शभाभवने इस् विशेषणं न भगिनी शभाभवने सभाभवने रामे वाट् इस् द विभक्ति भवने मीन्स् तृतीया विभक्ति Saptami. सप्तमी ओके सप्तमी so bhavane is like what phale isn't it ओके मैम phale रामे रामे पुल्लिङ्गं भवनम् इति नपुंसकलिङ्गपदम् अतः सभाभवने इति फलशब्दवत् सभाभवने त्रीणि चित्राणि सन्ति चित्राणि is what चित्राणि मीन्स् चित्रं मैम no विशेष्यम् or विशेषणं that is विशेषणं विशेष्यं चित्राणि is विशेष्यं मैम विशेष्यं विशेष्यं सभाभवने विशेषं न भगिनि त्रीणि इस् विशेषणं चित्राणि மூணு படங்கள் உள்ளன ஓகே ஓகே படங்கள் அப்படிங்கிறது வந்து விசேஷம் அத பத்தி தானே பேசுறோம் நம்ம ஓ சோ ஓகே எத்தனை படங்கள் மூணு படங்கள் சோ த்ரீணி சோ த்ரீணி த்ரீணி வந்து விசேஷணம் चित्राणि इस् विशेष्यं सम्यक् विजया भगिनी नेक्स्ट 3 वदतु विद्यालये चत्वारः अध्यापकाः पाठयन्ति विद्यालये पुल्लिङ्गं सप्तमी विभक्ति एकवचनं चत्वारः विशेषणपदं बहुवचनम् अध्यापकाः पुल्लिङ्गं बहुवचनं विशेषणपदं विशेष्यपदं क्षम्यतां पाठयन्ति लट्लकार बहुवचने सम्यक् अद्य चतस्रः विद्यार्थिन्यः कक्ष्यां न आगताः अद्य अव्यय समयपदं चतस्रः विशेषणपदं बहुवचनं स्त्रीलिङ्गं विद्यार्थिन्यः स्त्रीलिङ्गं विशेषणपदं विशेष्यपदं कक्ष्यां एकवचनं कथं भवति अत्र विद्यार्थी वा विद्यार्थिनी सम्यक् कक्ष्यां सप्तमी विभक्ति एकवचनं स्त्रीलिङ्गं द्वितीया विभक्ति कक्ष्या इति कक्ष्या प्रथमा विभक्ति कक्ष्याम् इति द्वितीया विभक्ति द्वितीया विभक्ति कक्ष्या स्त्रीलिङ्गं न आगताः इक्तप्रत्ययः सम्यक् स्त्रीलिङ्ग बहुवचनं चत्वारि फलानि वृक्षात् पतितानि
चत्वारि नपुंसकलिङ्गं ம் बहुवचनं ம் विशेषणपदं फलानि नपुंसकलिङ्गं विशेष्यपदं ம் नपुंसकलिङ्गं बहुवचनम् ओके பகவச்சனம் वृक्षात् पञ्चमी ஆ विभक्ति पुल्लिङ्गपदं पतितानि इत्तप्रत्ययो नपुंसकलिङ्ग बहुवचनं बहुवचनं सम्यक् बहु सम्यक् अस्तु दीप्ति भगिनी अस्तु भगिनि द्वौ बालकौ भाषणं कृतवन्तौ हियर् विशेष्य बालकौ द्विवचन द्वौ विशेषणं द्विवचनं वेरि and kriya is this tavatu pratyaya I think द्विवचन so कृतवन्तौ and कृतवन्तौ next द्वे बालिके गीतं गीतवत्यौ so this is also same because of strilinga kriya is gitavatau and same tavatu and visheshya strilinga balike dvivachana and visheshanam dve strilinga so dve it became वेरि गुड then mahyam dve patre agate yeah mahyam dve patre agate patre visheshya dve visheshanam both are in napunsakalinga and mahyam it is there what is this asmad sabda वेरि गुड mame mayam it's chaturthi I think चतुर्थी वेरि गुड आगते सम्यक् बहु सम्यक् ओके नेक्स्ट दिस वन उषा भगिनी yes ma'am yes bagini कर्मकरः कर्मकरः उद्याने एकं वृक्षं कर्तितवान् कर्तितवान् हाँ ஸோ இதில் என்னது விசேஷம் விசேஷணம் எஸ் மேம் இந்த வரேன் மேம் கொஞ்சம் இது ட்ரபிள் ஆயிடுச்சு மேம் இந்த வரேன் மேம் ஒன்றும் பிரச்சனை இல்லை சொல்லு ஸ்கிரீன் ஏதோ லாக் ஆயிடுச்சு மேம் ஓ ஒரு ஃபோன் வந்தது ஸ்கிரீன் லாக் ஆயிடுச்சு இதோ வரேன் மேம் ஓகே ஓகே இப்போ சொல்கிறேன்ல ஆ ஆ சொல் மேடம் பகி நான் சொல்றேன் மேம் கர்மகரக உத்யானே ஏக்கம் விருட்சம் கர்த்தித்தவான் வெரி குட் கர்மகரக கர்மகரக உத்யானே ஏகம் விருட்சம் இருக்கு இதுல எது விசேஷம் which is விசேஷணம் what is the விபக்தி மேடம் விருட்சம் இஸ் எ விசேஷம் விசேஷம் வெரி குட் एकम एकं विशेषणं विशेषणं विभक्ति किम विभक्ति उद्याने द्वितीया विभक्तिया मैम द्वितीया विभक्ति सम्यक् ओके नेक्स्ट वन व्याधः व्याधः एकेन बाणेन पक्षिणं मारितवान् सम्यक् मैडम विद्याधः व्याधः व्याधः ये व्हाट इज द मीनिंग मैम व्याधः इज हंटर हंटर ஓகே ஏகேன பாணேன ஓகே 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 ஒரு வேடன் வந்து பட்சியை வந்து இது பண்றான் அடிக்கிறான் வேட்டையாடுகிறான் சோ பக்ஷினம் விசேஷணம் ना भगिनी नो मैम
पक्षिणं विशेषं Gold. एकेन बाणेन ओके एकेन बाणेन विशेषणं विच इज विशेषणम् एकेन वा बाणेन वा बाणेन बाणेन विशेष्यं विशेषणं किम् पक्षिणं न विशेषणं बाणेन with the arrow how many arrow with the one arrow so என்ன வரும் one arrow அப்ப என்னது arrowக்கு எத்தனை what is how many arrow பத்தி சொல்லக்கூடியது எது ஒரு ஏகேன பாணேன so ஒரு ஏகேன is the விசேஷணம் பாணேன is the விசேஷ்யம் okay ma'am now understand ma'am okay ma'am ஏகேன is the விசேஷணம் no விசேஷ்யம் no விசேஷணம் ஏகேன விசேஷணம் okay பாணேன எதை பத்தி சொல்லுறதோ that is விசேஷணம் எதை பத்தி சொல்லப்படுறதோ அது விசேஷ்யம் so பாணேன is விசேஷ்யம் விசேஷ்யம் that is விசேஷணம் விசேஷணம் ஏகேன is telling something about the பாணேன okay so it is one so that is ஏகேன so that is விசேஷணம் விசேஷணம் பாணேன விசேஷ்யம் next one third one Bhakshinam is the lingam, ma'am. Lingam. That you leave it. We have completed with the this one. No, Visheshanam Vishesham is over. Come to the third one. Grame ekasmin grihe veda patah prachalati. Atra pashato ekasmin grihe iti bhavati. Okay. Ekasmin grihe. Grame ekasmin grihe. विदे पाठः वेदपाठः प्रचलति ओके एकपाठः प्रचलति ओके हियर एकस्मिन् गृहे एकस्मिन् इज अ विशेषणं वेरी गुड गृहे विशेष्यं very good that's it so here you can see that grame is also in saptami vibhakti. So because it is given in bold, we will say that ekasmin grihe is this. But you see, grame is also in bold. It is in saptami vibhakti. So why not ekasmin grame? So ekasmin is the visheshanam and grame is the visheshyam. Why don't you say that? The numbers will come before the noun or the noun. In Sanskrit, that is not a problem. No, I can put it anywhere. No. Can it be? No. It will change the meaning because it is ekasmin in the village. In a village, that is inside a house. So the house is having the visheshan. Yeah. Exactly. Correct. The house is having the visheshan. Why? Because ekasmin grame, I can say ekasmin grame, right? But ekasmin grame in the village, it describes the grihe. Correct. Exactly. Very good. Now you see next one, fourth one, Vijaya Bhagini. 4, 5, 6 you do. कार्यक्रमे एकया बालिकया गीतं गीयते एकया बालिकया विशेष्यम् एकया विशेषणं विभक्ति किम् विभक्ति चतुर्थी विभक्ति एकस्यां कपाटिकायां चतुर्थी न सारी एकया बालिकया तृतीया विभक्ति एकस्यां कपाटिकायां केवलं क्रीडनकानि सन्ति एकस्यां कपाटिकायां सप्तमी कपाटिकायां विशेष्यं एकस्यां विशेषणं स्त्रीलिंगं सम्यक् बहु सम्यक् प्रधानमन्त्री त्रिभिः जनैः सह वार्तालापं कृतवान् त्रिभिः जनैः तृतीया विभक्ति स्त्री पुल्लिङ्गपदं जनैः विशेष्यं त्रिभिः विशेषणं बहु सम्यक्
Very nice. Next. त्रयाणां पुस्तकानां नामानि सः सम्यक् ज्ञातवान्. So त्रयाणां पुस्तकानां, here विशेष्य पुस्तकानां and विशेषणं त्रयाणां, both are in नपुंसकलिङ्ग. Next, नगरे त्रिषु स्थलेषु विभक्ति yeah त्रयाणां पुस्तकानां षष्टि बहुवचनं. षष्टि बहुवचनं. So नगरे त्रिषु स्थलेषु कोलाहलः प्रवृत्तः. Same सप्तमी विभक्ति this is and सप्तमी बहुवचनं is it? Very good. And this is sthalam, it is napunsakalinga, both are okay. Okay, then sthalesu is the visheshya, trishu is the visheshanam. Yeah, correct. Kandole chatvari phalani uttamani santi. Chatvari phalani both are napunsakalinga, phalani visheshya, chatvari visheshanam, and these are in prathama vibhakti. Next, that's all over for me. Yeah, 7, 8, 9 over. So let's see more. Here, if you see, actually speaking, yes, Vijaya Bhagini. Uttamani is also there, na? That is Uttamani Visheshanam. That is also the Visheshanam here. Kandole Chatvari Uttamani Phalani Santi. Iti vayam vaktum shakyate kila. Atra Uttamani is also the Visheshanam for Phalani. Okay, so Phalani has got two Visheshanam here. One is Chatvari, one is Uttamani. So because we are learning Sankhya Vachaka, they have put Chatvari in the bold letters. Okay. Right. Next. चतुरः बालकान् माता आहूतवती. चतुरः is a visheshanam. It's the visheshanam. Balakan is a visheshyam. Very good. Then this is the what does this mean? What is the meaning of this sentence? Balakan Mata Ahutavati. 4 boys. Very good. Mata, that is mother, called the 4 boys. Four boys. This vibhakti is correct. Dvitiya vibhakti. Samyak. Bahu samyak. Next one. Karyakrame Chatasraha Bhaginiyah Samyak Karyam Bhaginyah Karyam Krutavadyah. Here Chatasraha is a Visheshanam. Very good. Bhaginyah ji. Very good. Say. Bhaginyah is Visheshyam. Visheshyam. Samyak. Visheshyam. Lingam kim? Lingam? Karyakrame. Chatasraha bhaginyah lingam kim? Okay. Chatasraha bhaginyah means First. Bhagini is what? What lingam? Bhagini. Lingam means Strilingam, ma'am. Strilingam, correct. So this is also Strilingam. Strilingam. Vibhakti, ma'am. Vibhakti. Vibhakti kim? Yaha Bhagini. Ka vadati?
अन्य कोऽपि प्रथमा विभक्ति प्रथमा विभक्ति कार्यक्रमे see when you see the kriya padam here kritavattyah so bhaginyah kritavattyah so who is doing bhaginyah doing so whoever is doing that becomes the karta so chatasrah bhaginyah prathama vibhakti इकारान्त नदी शब्द समानं नदी नद्यौ नद्यः भगिनी भगिन्यौ भगिन्यः सम्यक् बहु सम्यक् नेक्स्ट वन சொல்லுங்க वने மேம் நானே சொல்லவா மேம்? நீங்க மூணு சொல்லிட்டீங்களா? சொல்லிட்டேன் மேம். ஓகே ஓகே नेक्स्ट विजया भगिनी you say to वने भगिनी will do वने चतस्रुभिः धेनुभिः सह वत्सः चरति चतस्रुभिः धेनुभिः तृतीया विभक्ति धेनुभिः विशेष्य चतस्रुभिः विशेषणं चतस्रुभिः पुल्लिङ्गपदं Ditya, I think. Ditya, na? Tritiya will not come. Ditya will come, I think so. this is तृतीया विभक्ति थर्ड विभक्ति तृतीया विभक्ति सह थर्ड करेक्ट धेनुः पुल्लिङ्गपदं अस्तु पुल्लिङ्ग द्वयोः वृक्षयोः औन्नत्यं पश्य पुल्लिङ्गं न भवति धेनुः स्त्रीलिङ्गपदं स्त्रीलिङ्गपदम् अतः एव चतस्रुभिः इति वयं चतस्रुभिः धेनुः द्वयोः वृक्षयोः औन्नत्यं पश्य वृक्षयोः विशेष्यपदं द्वयोः विशेषणपदं वृक्षः पुल्लिङ्गरूपं finished ओके दीप्ति भगिनी Ma'am, I have doubt that Dhenubhi, no, Chatusrivihi Dhenubhi Saha Vatsah Charati, right? So here, the Vatsya means a person or a child. calf yes A calf, okay, fine. So with the calf, these four cows are grazing, right? So why Tritiya? Why not Ditya? why tritiya Why not Ditya? Ditya also comes with Saha, no? Sometimes. no saha will always come with only tritiya Oh, Vina will come sometimes Ditya or Vina what? can come with tritiya There is my confusion. Okay, got it. Got it. That was. last I was one, confusing. Yeah, I was confusing with these two. Okay, No fine. problem. Thank you. Next one, I will tell. द्वे बालिके विद्यालये सम्यक् पठतः. So बालिका शब्द then both are स्त्रीलिंग. द्वे बालिके विशेष्य बालिके and द्वे is विशेषणम. very good Fine, correct. Okay, vibhakti. So done. द्वे बालिके विद्यालये. Yeah, this is प्रथम विभक्ति. द्वे बालिके विद्यालये सम्यक् पठतः yes Okay, correct. द्वौ बालकौ वेगेन धावतः. It is पुल्लिंग. बहु सम्यक् So द्वौ बालकौ वेगेन प्रथम विभक्ति only. बालकौ विशेषण विशेष्य बालकौ विशेष्य द्वौ विशेषण. बहु सम्यक् Okay. so I think you all have got a grip of this right Yeah, thank you so much. Understood Nicely you made us understand. so one more exercise is that I think you can do it on your own it is there in your notebook textbook so this one nagare shat mandirani santi okay this is for the other numbers shat dasha shad sapta ashta pancha okay the same as what we have done now this I think you can do it okay do it as a practice and if there is any doubt you let me know okay so we'll wind up the class here today सर्वे भवन्तु सुखिनः
सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ